नमः। हरिः ॐ। स्वधायै नमः। स्वधाया इति स्वाधायै। नमो वः वः पितरः पितरो मन्यवे मन्यवे नमः। नमो वः वः पितरः पितरो घोराय घोराय पितरः पितरो नमः। नमो वः वो ये य एतस्मिन् एतस्मिन् लोके लोके स्थ स्थ युष्मान् युष्मागस्ते तेनो अनुये येऽस्मिन् अस्मिन् लोके लोके मां मां ते तेनो अनुये य एतस्मिन् एतस्मिन् लोके लोके स्थ स्थ यूयं यूयं तेषां तेषां वसिष्ठाः वसिष्ठा भूयास्त भूयास्त ये येऽस्मिन् अस्मिन् लोके लोकेऽहम् अहं तेषां तेषां वसिष्ठः वसिष्ठो भूयासं भूयासं प्रजापते प्रजापतेन प्रजापत इति प्रजापते न त्वत् त्वदेतानि एतान्यन्यः अन्यो विश्वा विश्वा जातानि जातानि परि परिता ता बभूव बभूवेति बभूव यत्कामास्ते यत्कामा इति यत् कामाः ते जुहुमः जुहुमस्तत् तन्नः नो अस्तु अस्तु वयं वयज्ञस्याम स्याम पतयः पतयो रयीणां रयीणामिति रयीणां देवकृतस्यैनसः देवकृतस्येति देवकृतस्य एनसो वयजनम् अवयजनमसि अवयजनमित्यवयजनम् असि मनुष्यकृतस्य मनुष्यकृतस्यैनसः मनुष्यकृतस्येति मनुष्यकृतस्य एनसो वयजनम् अवयजनमसि अवयजनमित्यवयजनम् असि पितृकृतस्य पितृकृतस्यैनसः पितृकृतस्येति पितृकृतस्य एनसो वयजनम् अवयजनमसि अवयजनमित्यवयजनम् अस्यप्सु अप्सु धौतस्य अप्स्वित्यप्सु धौतस्य सोम सोमदेव देवते ते नृभिः नृभिः सुतस्य नृभिरिति नृभिः सुतस्येष्टयजुषः इष्टयजुषस्तुतस्तोमस्य इष्टयजुष इतीष्टयजुषः स्तुतस्तोमस्य शस्तोत्थस्य स्तुतस्तोमस्येति स्तुतस्तोमस्य शस्तोत्थस्य यः शस्तोत्थस्येति शस्त उक्थस्य यो भक्षः भक्षो अश्वसनिः अश्वसनिर्यः अश्वसनिरित्यश्वसनिः यो गोसनिः गोसनिस्तस्य गोसनिरिति गोसनिः तस्य ते ते पितृभिः पितृभिर्भक्षं कृतस्य पितृभिरिति पितृभिः भक्षं कृतस्योपहूतस्य भक्षं कृतस्येति भक्षं कृतस्य उपहूतस्योपहूतः उपहूतस्येत्युपहूतस्य। उपहूतो भक्षयामि उपहूत इत्युपहूतः भक्षयामीति भक्षयामि। महीनां पयः पयोऽसि असि विश्वेषां विश्वेषां देवानां देवानां तनूः तनूर्हृद्ध्यासम् हृद्ध्यासमद्य अद्य पृषतीनां ग्रहम् ग्रहम् पृषतीनां ग्रहः ग्रहोऽसि असि विष्णोः विष्णोर्हृदयम् हृदयमसि अस्येकम् एकमिष इष विष्णुः विष्णुस्त्वा त्वानु अनुवी विचक्रमे चक्रमे भूतिः भूतिर्दध्ना दध्ना घृतेन घृतेन वर्धताम् वर्धताम् तस्य तस्य मा मेष्टस्य इष्टस्य वीतस्य वीतस्य द्रविणम् द्रविणमा आगम्यात् गम्याज्ज्योतिः ज्योतिरसि असि वैश्वानरम् वैश्वानरम् पृश्नियै पृश्नियै दुग्धम् दुग्धं यावती यावती द्यावा पृथिवी यावती इति यावती द्यावा पृथिवी महित्वा द्यावा पृथिवी इति द्यावा पृथिवी महित्वा यावत् महित्वेति महित्वा यावच्च च सप्त सप्त सिन्धवः सिन्धवो वितस्थुः वितस्थुरिति वितस्थुः तावन्तमिन्द्र इन्द्रते ते ग्रहम् ग्रहगुं सह सहोर्जा ऊर्जा गृह्णामि गृह्णाम्यस्तृतम् अस्तृतमित्यस्तृतम् यत्कृष्णशकुनः कृष्णशकुनः पृषदाज्यम् कृष्णशकुन इति कृष्णशकुनः पृषदाज्यममृषेत् पृषदाज्यमिति पृषत् आज्यम् अवमृषेच्छूद्राः अवमृषेदित्यवमृषेत् शूद्रा अस्य अस्य प्रमायुकाः प्रमायुकाः स्युः प्रमायुका इति प्रमायुकाः स्युर्यत् यच्छ्वा श्वावमृषेत् अवमृषेच्चतुष्पादः अवमृषेदित्यवमृषेत् चतुष्पादोऽस्य चतुष्पाद इति चतुः पादः अस्य पशवः पशवः प्रमायुकाः प्रमायुकाः स्युः प्रमायुका इति प्रमायुकाः स्युर्यत् यत्स्कन्देत् स्कन्देद्यजमानः यजमानः प्रमायुकः प्रमायुकः स्यात् प्रमायुक इति प्रमायुकः स्यात् पशवः पशवो वै वै पृषदाज्यम् पृषदाज्यम् पशवः पृषदाज्यमिति पृषत् आज्यम् पशवो वै वा एतस्य एतस्य स्कन्दन्ति स्कन्दन्ति यस्य यस्य पृषदाज्यम् पृषदाज्यज्ञस्कन्दति पृषदाज्यमिति पृषत् आज्यम् स्कन्दति यत् यत्पृषदाज्यम् पृषदाज्यम् पुनः पृषदाज्यमिति पृषत् आज्यम् पुनर्गृह्णाति गृह्णाति पशून् पशूनेव एवास्मै अस्मै पुनः पुनर्गृह्णाति गृह्णाति प्राणः प्राणो वै। प्राण इति प्राणः वै पृषदाज्यम् प्राणः पृषदाज्यमिति पृषत् आज्यम् प्राणो वै प्राण इति प्राणः वा एतस्य स्कन्दति यस्य पृषदाज्यग्स्कन्दति पृषदाज्यमिति पृषत् आज्यम् स्कन्दति यत् पृषदाज्यम् पुनः पृषदाज्यमिति पृषत् आज्यम् पुनर्गृह्णाति प्राणमेव प्राणमिति प्राणम् एवास्मै अस्मै पुनः पुनर्गृह्णाति हिरण्यमवधाय अवधाय गृह्णाति अवधायेत्यवधाय गृह्णात्यमृतम् अमृतम् वै हिरण्यम् प्राणः पृषदाज्यम् प्राण इति प्राणः पृषदाज्यममृतम् पृषदाज्यमिति पृषत् आज्यम् अमृतमेव एवास्य अस्य प्राणे दधाति प्राण इति प्राणे दधाति शतमानम् भवति शतमानमिति शतमानम् भवति शतायुः पुरुषः शतायुरिति शता आयुः पुरुषः शतेन्द्रिय आयुषि शतेन्द्रिय इति शता इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतितिष्ठति तिष्ठत्यश्वम् अश्वमव अवघ्रापयति घ्रापयति प्राजापत्यः प्राजापत्यो वै प्राजापत्य इति प्राजापत्यः वा अश्वः प्राजापत्यः प्राजापत्यः प्राणः प्राजापत्य इति प्राजापत्यः प्राणस्वात् प्राण इति प्राणः स्वादेव एवास्मै अस्मै योनेः प्राणन्निः प्राणमिति प्राणम् निर्मिमीते मिमीते वि वै वा एतस्य यज्ञः यज्ञश्छिद्यते छिद्यते यस्य पृषदाज्यम् पृषदाज्यग्स्कन्दति पृषदाज्यमिति पृषत् आज्यम् स्कन्दति वैष्णव्या वैष्णव्यर्चा ऋचा पुनः पुनर्गृह्णाति गृह्णाति यज्ञः यज्ञो वै विष्णुः विष्णुर्यज्ञेन यज्ञेनैव एव यज्ञम् यज्ञगुंसम् सन्तनोति तनोतीति तनोति देव सवितः सवितरेतत् एतत्ते ते प्राह आह तत् तत्प्र च सुव प्र च यज बृहस्पतिः बृहस्पतिर्ब्रह्मा ब्रह्मायुष्मत्याः आयुष्मत्या ऋचो मा गाता गात तनूपात् साम्नः तनूपादिति तनूपात् साम्नः सत्याः सत्यावः व आशिषः आशिषः सन्तु। आशिष इत्याशिषः सन्तु सत्याः सत्या आकूतयः आकूतय ऋतम् आकूतय इत्याकूतयः ऋतं च सत्यं सत्यं च वदत वदत स्तुत स्तुत देवस्य देवस्य सवितुः सवितुः प्रसवे प्रसवे स्तुतस्य प्रसव इति प्रसवे स्तुतस्य स्तुतं स्तुतमसि अस्योर्जम् ऊर्जं मह्यं मह्यज्ञस्तुतं स्तुतं दुहां दुहामा आमा मा स्तुतस्य स्तुतस्य स्तुतं स्तुतं गम्यात् गम्याच्छस्त्रस्य शस्त्रस्य शस्त्रं शस्त्रमसि अस्यूर्जम् ऊर्जं मह्यं मह्यगुं शस्त्रं शस्त्रं दुहां दुहामा आमा मा शस्त्रस्य शस्त्रस्य शस्त्रं शस्त्रं गम्यात् गम्यादिन्द्रियावन्तः इन्द्रियावन्तो वनामहे इन्द्रियावन्त इतीन्द्रियावन्तः वनामहे धुक्षीमहि धुक्षीमहि प्रजां प्रजामिषम् प्रजामिति प्रजाम् इषमितीषम् सा मे सत्या सत्याशीः आशीर्देवेषु आशीरित्याशीः देवेषु भूयात् भूयात् ब्रह्मवर्चसम् ब्रह्मवर्चसं मा ब्रह्मवर्चसमिति ब्रह्मवर्चसं मा आगम्यात् गम्यादिति गम्यात् यज्ञो बभूव बभूव सः स आ बभूव बभूव सः स प्रजज्ञे जज्ञे सः स वावृधे वावृध इति वावृधे स देवानां देवानामधिपतिः अधिपतिर्बभूव अधिपतिरित्यधिपतिः बभूव सः सो अस्मान् अस्मागुम् अधिपतीन् अधिपतीन् करोतु अधिपतीनित्यधिपतीन् करोतु वयं वयज्ञस्याम स्याम पतयः पतयो रयीणां रयीणामिति रयीणां यज्ञो वा वै वै यज्ञपतिं यज्ञपतिं दुहे यज्ञपतिमिति यज्ञपतिं दुहे यज्ञपतिः यज्ञपतिर्वा यज्ञपतिरिति यज्ञपतिः वा यज्ञं यज्ञं दुहे दुहे सः स यः यस्तुतशस्त्रयोः स्तुतशस्त्रयोर्दोहः स्तुतशस्त्रयोरिति स्तुता शस्त्रयोः दोहमविद्वान् अविद्वान् यजते यजते तं यज्ञः यज्ञो दुहे दुहे सः स इष्ट्वा इष्ट्वा पापीयान् पापीयान् भवति भवति यः य एनयोः एनयोर्दोहं दोहं विद्वान् विद्वान् यजते यजते सः स यज्ञं यज्ञं दुहे दुहे सः स इष्ट्वा इष्ट्वा वसीयान् वसीयान् भवति भवति स्तुतस्य स्तुतस्य स्तुतं स्तुतमसि अस्यूर्जम् ऊर्जं मह्यं मह्यज्ञस्तुतं स्तुतं दुहां दुहामा आमा मा स्तुतस्य स्तुतस्य स्तुतं। स्तुतम् गम्यात् गम्याच्छस्त्रस्य शस्त्रस्य शस्त्रम् शस्त्रमसि अस्यूर्जम् ऊर्जम् मह्यम् मह्यगुम् शस्त्रम् शस्त्रम् दुहाम् दुहामा आमा मा शस्त्रस्य शस्त्रस्य शस्त्रम् शस्त्रम् गम्यात् गम्यादिति इत्याह आहैषः एष वै वै स्तुतशस्त्रयोः स्तुतशस्त्रयोर्दोहः स्तुतशस्त्रयोरिति स्तुतशस्त्रयोः दोहस्तम् तं यः य एवम् एवम् विद्वान् विद्वान् यजते यजते दुहे दुह एव एव यज्ञम् यज्ञमिष्ट्वा इष्ट्वा वसीयान् वसीयान् भवति भवतीति भवति श्येनाय पत्वने पत्वने स्वाहा स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमो विष्टम्भाय विष्टम्भाय धर्मणे विष्टम्भायेति विस्तम्भाय धर्मणे स्वाहा स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः परिधये परिधये जनप्रधनाय परिधय इति परिधये जनप्रधनाय स्वाहा जनप्रधनायेति जनप्रधनाय स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नम ऊर्जे ऊर्जे होत्राणाम् होत्राणाग स्वाहा स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः पयसे पयसे होत्राणाम् होत्राणाग स्वाहा स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमः प्रजापतये प्रजापतये मनवे प्रजापतय इति प्रजापतये मनवे स्वाहा स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नम ऋतम् ऋतमृतपाः ऋतपाः सुवर्वाट् ऋतपा इत्यर्तपाः सुवर्वाट् स्वाहा सुवर्वाडिति सुवः वाट् स्वाहा वट् वट् स्वयमभिगूर्ताय स्वयमभिगूर्ताय नमः स्वयमभिगूर्तायेति स्वयम् अभिगूर्ताय नमस्तृम्पन्ताम् तृम्पन्तागुं होत्राः होत्रा मधोः मधोर्घृतस्य घृतस्य यज्ञपतिम् यज्ञपतिमृषयः यज्ञपतिमिति यज्ञपतिम् ऋषय एनसाहुः आहुरित्याहुः प्रजा निर्भक्ताः प्रजा इति प्रजाः निर्भक्ता अनुतप्यमानाः निर्भक्ता इति निः भक्ताः अनुतप्यमाना मधव्यौ अनुतप्यमाना इत्यनुतप्यमानाः मधव्यौ स्तोकौ स्तोकावप अपतौ। तौ रराध रराधेति रराध सन्नः नस्ताभ्याम् ताभ्यागुं सृजतु सृजतु विश्वकर्मा विश्वकर्मा घोराः विश्वकर्मेति विश्वकर्मा घोरा ऋषयः ऋषयो नमः नमो अस्तु अस्त्वेभ्यः एभ्य इत्येभ्यः चक्षुष एषाम् मनसः मनसश्च च सन्धौ सन्धौ बृहस्पतये सन्धाविति सन्धौ बृहस्पतये महि महिषत् सद्युमत् द्युमन्नमः द्युमदिति द्युमत् नम इति नमः नमो विश्वकर्मणे विश्वकर्मणे सह विश्वकर्मण इति विश्वकर्मणे स उपातु पात्वस्मान् अस्माननन्यान् अनन्यान् सोमपान् सोमपान् मन्यमानः सोमपानिति सोमपान् मन्यमान इति मन्यमानः प्राणस्य विद्वान् प्राणस्येति प्राणस्य विद्वान् समरे समरेण समर इति समरे न धीरः धीर एनः एनश्चक्रुवान् चक्रुवान् महि महि बद्धः बद्ध एषाम् एषामित्येषाम् तं विश्वकर्मन् विश्वकर्मन् विश्वकर्मन्निति विश्वकर्मन् प्रमुञ्च मुञ्च स्वस्तये स्वस्तये ये भक्षयन्तः भक्षयन्तो न वसूनि वसून्यानृहुः आनृहुरित्यानृहुः यानग्नयः अग्नयोऽन्वतप्यन्त अन्वतप्यन्त धिष्णिजाः अन्वतप्यन्तेत्यनु अतप्यन्त धिष्णिया इयम् तेषाम् तेषामभया अवया दुरिष्ट्यै दुरिष्ट्यै स्विष्टिम् दुरिष्ट्या इति दुः इष्ट्यै सृष्टिन्नः सृष्टिमिति सु इष्टिम् नस्ताम् ताम् कृणोतु कृणोतु विश्वकर्मा विश्वकर्मेति विश्वकर्मा नमः पितृभ्यः पितृभ्यो अभि पितृभ्य इति पितृभ्यः अभि ये नः नो अख्यन् अख्यन् यज्ञकृतः यज्ञकृतो यज्ञकामाः यज्ञकृत इति यज्ञकृतः यज्ञकामाः सुदेवाः यज्ञकामा इति यज्ञकामाः सुदेवा अकामाः सुदेवा इति सुदेवाः अकामावः वो दक्षिणाम् दक्षिणान्न न नीनिम नीनिममा मानः नस्तस्मात् तस्मादेन सह एन सः पापयिष्ट पापयिष्टेति पापयिष्ट यावन्तो वै सदस्याः सदस्यास्ते ते सर्वे सर्वे दक्षिण्याः दक्षिण्यास्तेभ्यः तेभ्यो यः यो दक्षिणाम् दक्षिणान्न न नयेत् नयेदा ऐभ्यः एभ्यो वृश्येत वृश्येत यत् यद्वैश्वकर्मणानि वैश्वकर्मणानि जुहोति वैश्वकर्मणानीति वैश्वकर्मणानि जुहोति सदस्यान् सदस्यानेव एव तत् तत्प्रीणाति प्रीणात्यस्मे अस्मे देवासः। अस्मे इत्यस्मे देवासो वपुषे वपुषे चिकित्सत चिकित्सत यमाशिरा आशिरा दम्पती दम्पती वामम् दम्पती इति दम्पती वाममश्नुतः अश्नुत इत्यश्नुतः पुमान् पुत्रः पुत्रो जायते जायते विन्दते विन्दते वसु वस्वथ अथ विश्वे विश्वे अरपाः अरपा एधते एधते गृहः गृह इति गृहः आशीर्दाया दम्पती आशीर्दायेत्याशीः दाया दम्पती वामम् दम्पती दम्पती वाममश्नुताम् अश्नुतामरिष्टः अरिष्टो रायः रायः सचताम् सचतागुं समोकसा समोकसेति सम् ओकसा य आसिचत् असिचत् सन्दुग्धम् सन्दुग्धम् कुम्भ्या सन्दुग्धमिति सन्दुग्धम् कुम्भ्या सह सहेष्टेन इष्टेन यामन् यामन्नमतिम् अमतिम् जहातु जहातु सः स इति सः सर्पिर्ग्रीवी पीवरी सर्पिर्ग्रीवीति सर्पिः ग्रीवी पीवर्यस्य अस्य जाया जाया पीवानः पीवानः पुत्राः पुत्रा अकृशासः अकृशासो अस्य अस्येत्यस्य सहजानिर्यः सहजानिरिति सहजानिः यः सुमखस्य मानः सुमखस्य मान इन्द्राय सुमखस्य मान इति सुमखस्य मानः इन्द्रायाशिरम् आशिरगुं सह सह कुम्भ्या कुम्भ्यादात् अदादित्यदात् आशीर्मे आशीरित्याशीः म ऊर्जम् ऊर्जमुत उत सुप्रजास्त्वम् सुप्रजास्त्वमिषम् सुप्रजास्त्वमिति सुप्रजाः त्वम् इषम् दधातु दधातु द्रविणम् द्रविणगुं सवर्चसम् सवर्चसमिति स वर्चसम् सञ्जयन् क्षेत्राणि सञ्जयन्निति सञ्जयन् क्षेत्राणि सहसा सहसाहम् अहमिन्द्र इन्द्र कृण्वानः कृण्वानो अन्यान् अन्यागुम् अधरान् अधरान् सपत्नान् सपत्नानिति सपत्नान् भूतमसि असि भूते भूते मा माधाः धामुखम् मुखमसि असि मुखम् मुखम् भूयासम् भूयासम् द्यावा पृथिवीभ्याम् त्वा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्याम् त्वा परिगृह्णामि गृह्णामि विश्वे विश्वे त्वा त्वा देवाः देवा वैश्वानराः वैश्वानराः प्रच्यावयन्तु च्यावयन्तु दिवि दिवि देवान् देवान् दृगुंहान्तरिक्षे अन्तरिक्षे वयागुंसि वयागुंसि पृथिव्याम् पृथिव्याम् पार्थिवान् पार्थिवान् ध्रुवम् ध्रुवम् ध्रुवेण ध्रुवेण हविषा हविषा वा अवसोमम् सोमम् नयामसि नयामसीति नयामसि यथा नः नः सर्वम्। सर्वमित् यज्जगत् जगदयक्ष्मन् अयक्ष्मगो सुमनाः सुमना असत् सुमना इति सुमनाः असदित्यसत् यथा नः न इन्द्रः इन्द्र इत् इद्विषः विषः केवलीः केवलीः सर्वाः सर्वाः समनसः समनसः करत् समनस इति स मनसः करदिति करत् यथा नः नः सर्वाः सर्वा इत् इद्दिशः दिशोऽस्माकम् अस्माकं केवलीः केवलीरसन् असन्नित्यसन् यद्वै वै होता होताध्वर्यम् अध्वर्यमभ्याह्वयते अभ्याह्वयते वज्रम् अभ्याह्वयत इत्यभि आह्वयते वज्रमेन एनमभि अभिप्र प्रवर्तयति वर्तयत्युक्थशाः उक्थशा इति उक्थशा इत्युक्थशाः इत्याह आह प्रातः सवनं प्रतिगीर्य प्रातः सवनमिति प्रातः सवनं प्रतिगीर्य त्रीणि प्रतिगीर्येति प्रतिगीर्य त्रीण्येतानि एतान्यक्षराणि अक्षराणि त्रिपदा त्रिपदा गायत्री त्रिपदेति त्रिपदा गायत्री गायत्रम् गायत्रम् प्रातः सवनं गायत्र्या प्रातः सवनमिति प्रातः सवनं गायत्र्यैव एव प्रातः सवने वज्रम् प्रातः सवन इति प्रातः सवने वज्रमन्तः अन्तर्धत्ते धत्त उक्थम् उक्थम् वाची वाचीति इत्याह आह माध्यन्दिनम् माध्यन्दिनगो सवनम् सवनम् प्रतिगीर्य प्रतिगीर्य चत्वारि प्रतिगीर्येति प्रतिगीर्य चत्वार्येतानि एतान्यक्षराणि अक्षराणि चतुष्पदा चतुष्पदा त्रिष्टुप् चतुष्पदेति चतुः पदा त्रिष्टुप् त्रैष्टुभम् त्रैष्टुभम् माध्यन्दिनम् माध्यन्दिनगो सवनम् सवनं त्रिष्टुभा त्रिष्टुभैव एव माध्यन्दिने माध्यन्दिने सवने सवने वज्रम् वज्रमन्तः अन्तर्धत्ते धत्त उक्थम् उक्थम् वाची वाचीन्द्राय इन्द्रायेति इत्याह आह तृतीयसवनम् प्रतिगीर्य तृतीयसवनमिति तृतीय सवनम् प्रतिगीर्य सप्त प्रतिगीर्येति प्रतिगीर्य सप्तैतानि एतान्यक्षराणि अक्षराणि सप्तपदा सप्तपदा शक्वरी सप्तपदेति सप्तपदा शक्वरी शाक्वरः शाक्वरो वज्रः वज्रो वज्रेण वज्रेणैव एव तृतीयसवने वज्रम् तृतीयसवन इति तृतीय सवने वज्रमन्तः अन्तर्धत्ते धत्ते ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः स तु त्वयि वा अध्वर्युः अध्वर्युः स्यात् स्याद्यः यो यथा सवनं प्रतिगरे यथा सवनमिति यथा सवनं प्रतिगरे छन्दागुंसि। प्रतिगर इति प्रतिगरे छन्दागुंसि सम्पादयेत् सम्पादयेत्तेजः सम्पादयेदिति सम्पादयेत् तेजः प्रातः सवने प्रातः सवन आत्मन् प्रातः सवन इति प्रातः सवने आत्मन् दधीत दधीतेन्द्रियम् इन्द्रियम् माध्यन्दिने सवने सवने पशून् पशूगुस्तृतीय सवने तृतीय सवन इति तृतीय सवने इत्युक्थशाः उक्थशा इति उक्थशा इत्युक्थशाः इत्याह आह प्रातः सवनम् प्रतिगीर्य प्रातः सवनमिति प्रातः सवनम् प्रतिगीर्य त्रीणि प्रतिगीर्येति प्रतिगीर्य त्रीण्येतानि एतान्यक्षराणि अक्षराणि त्रिपदा त्रिपदा गायत्री त्रिपदेति त्रिपदा गायत्री गायत्रम् गायत्रम् प्रातः सवनम् प्रातः सवने प्रातः सवनमिति प्रातः सवनम् प्रातः सवन एव प्रातः सवन इति प्रातः सवने एव प्रतिगरे प्रतिगरे छन्दागुंसि प्रतिगर इति प्रतिगरे छन्दागुंसि सम्पादयति पादयत्यथो अथो तेजः अथो इत्यथो तेजो वै वै गायत्री गायत्री तेजः तेजः प्रातः सवनम् तेजः प्रातः सवनमिति प्रातः सवनम् तेज एव प्रातः सवन आत्मन् प्रातः सवन इति प्रातः सवने आत्मन् धत्ते धत्त उक्थम् उक्थम् वाची वाचीति इत्याह आह माध्यन्दिनम् माध्यन्दिनगुं सवनम् सवनम् प्रतिगीर्य प्रतिगीर्य चत्वारि प्रतिगीर्येति प्रतिगीर्य चत्वार्येतानि एतान्यक्षराणि अक्षराणि चतुष्पदा चतुष्पदा त्रिष्टुप् चतुष्पदेति चतुः पदा त्रिष्टुप् त्रैष्टुभम् त्रैष्टुभम् माध्यन्दिनम् माध्यन्दिनगुं सवनम् सवनम् माध्यन्दिने माध्यन्दिन एव एव सवने सवने प्रतिगरे प्रतिगरे छन्दागुंसि प्रतिगर इति प्रतिगरे छन्दागुंसि सम्पादयति पादयत्यथो अथो इन्द्रियम् अथो इत्यथो इन्द्रियं वै वै त्रिष्टुग् त्रिष्टुगिन्द्रियम् इन्द्रियं माध्यन्दिनम् माध्यन्दिनगुं सवनम् सवनमिन्द्रियम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ओम्। गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द। ॐ नमो नारायणाय।